किञ्चित् जलम् अपि मिलति चेत् उत्तमम्। अन्ये विभाग संयोजक महोदयाः, अन्ये भ्रातरः भगिन्यश्च। अहं बौद्धिक निमित्तं न आगतवान् सर्वप्रथमं कि अद्य महोदयस्य बौद्धिकमस्ति, यत् महोदयः किमपि वदिष्यति, वयं किमपि करिष्यामः। अद्य अहं केवलं चर्चानिमित्तम् आगतवान् अस्मि। अहं भवद्भिः सह केवलं सामान्य चर्चां करिष्यामि, सम्भाषणं करिष्यामि। अस्माकं अद्य कति दिनं व्यतीतम् अत्र? चत्वारि दिनानि व्यतीतानि। वयं पठितवन्तः, मम नाम, भवतः नाम, अन्ये अपि बहवः विषयाः वयं पठितवन्तः। तेषु एव वयम् इतः गत्वा किं करिष्यामः इति मम प्रश्नः अस्ति कि अहम् अत्र 7 दिनानि यावत् अस्मि अहं, किन्तु इतः गत्वा मम कार्यं किम्? अत्र सम्भाषणं पठितवान् 7 दिनानि यावत्, इतः गत्वा वयं किं करिष्यामः? अहं भाषणं कर्तुं न आगतवान्, अहं तु भवद्भिः सह चर्चा, बहु अनुजः अस्मि सर्वेषाम् अपेक्षया, यत् ज्येष्ठाः अपि विराजमानाः सन्ति अत्र। अहं केवलं सरलभावेन एव पृच्छामि, इतः गत्वा वयं किं करिष्यामः? अस्माकं किमपि अत्र आगमनस्य यत् किमपि कार्यस्य लक्ष्यं तु भवति एव। विना लक्ष्ये विना किमपि कार्यं न सम्भवति। यदा अस्माकं लक्ष्यमस्ति कि अहम् अत्र आगच्छामि, 7 दिनानि संस्कृतं पठिष्यामि, इतः गत्वा अहं किं करिष्यामि? किमपि तु अस्ति चेत् अत्र संस्कृतं पठित्वा केवलं गमिष्यामि गृहं, बस् पर्याप्तं, तावदेव। किं करिष्यामः इतः गत्वा? परन्तु केपि वदन्ति, चिन्ता नास्ति। संस्कृतं पाठयिष्यामि। उत्तमं, संस्कृतं पाठयिष्यामि, बहु उत्तमम्। अहमेकां कथां श्रावयामि। पूर्वं कथामध्ये एव अहं कथानन्तरम् अहं विषयं प्रविशामि, भवद्भिः सह चर्चां करिष्यामि। इत्युक्ते संस्कृतभारती यदा आरब्धा जाता, 1981 तः यदा कार्यम् एतस्य प्रारम्भः, तदा विनय महोदय, सीमन् महोदयः, मम रामबाबूजी महोदय, 4-5 एतादृशी एव युवकाः एव आसन् तत्र, ये संस्कृतं विषयं स्वीकृत्य ते अग्रे अग्रे किं कथं सम्भाषणं किं कथं करणीयं। महोदयः आसीत् अस्माकम्, एकः महोदयः, नाम अहं न वदिष्यामि, सः बहु सरलः, बहु सहज एव आसीत्। तस्य एतादृशी वर्गं कृतवान्, अनन्तरं महोदय उक्तवान् कि हाँ, भवान् गच्छतु, इदानीं भवान् शिबिरं चालयतु। इतः गत्वा तस्य कार्यं किं? मम कार्यम्, अहं संस्थाने शिबिरं चालयामि, यत्र कुत्रापि गत्वा शिबिरं चालयामि। सः इतः गतवान्, महोदय किं किं करणीयं? सः सर्वं यत्किमपि आसीत् सर्वं सम्यक् सज्जता कृतवान्। 7 दिनानि पर्यन्तं सम्भाषणशिबिरे पठितवान्। अनन्तरं सः गत्वा स्वकीयक्षेत्रे, दक्षिणक्षेत्रे एव, अत्र न कि यत्र संस्कृतम् अनुकूलिता अस्ति, अत्र अस्माकं क्षेत्रे संस्कृतमय अनुकूलिता अधिकमस्ति, किन्तु इदानीं यदि वयं पश्यामः चेत् दक्षिणक्षेत्रे अधिका अनुकूलित वातावरणमस्ति तत्र। अत्र यथा नास्ति तथा अत्र अपेक्षा तत्र बहु अधिकमस्ति। सः गतवान्, एकस्मिन् जनपद जिला मध्ये सः गतवान्, एकस्मिन् मोहल्ला भवति बस्ती मध्ये सः गतवान्। सः सम्यक् टङ्कणम् इत्यादिकं कारितवान्, पत्रम् इत्यादिकं निर्मितवान् कि श्वः परश्वः आरभ्य संस्कृतसम्भाषणं भविष्यति। भवद्भिः प्रत्येक गृहं गत्वा सः सम्भाषणस्य पत्रकं दत्तवान्। यथा अत्र आगमनस्य सूचना आसीत् भवतां समीपे, 23 दिनाङ्कारभ्य 24 दिनाङ्कारभ्य संस्कृतसम्भाषण प्रबोधनवर्गः अस्ति नर्मदापुरनगरे बुध्नी क्षेत्रे करुणाधाम आश्रमे इति सूचना आसीत् सर्वेषां समीपे। सः सर्वत्र गत्वा सूचनां दत्तवान्। सूचना अभवत्, दिनमपि आगतं यस्मात् दिनात् तस्य कार्यक्रमः भविष्यति इति। सम्भाषणशिबिरम् आसीत्, समयः आसीत् 3वादनतः 4वादनतः यत्किमपि समयः आसीत्। सः सम्पूर्णसज्जता कृतवान्, सरस्वती मातुः सज्जता आसन्दः स्थापितवान्। अतिथि कृते अधिकं न आसीत् तत्र वातावरणं, तर्हि अतिथिः न आसीत्, सः तस्वस्य एव पाठ्यबिन्दु, यदा अत्र सम्भाषणशिबिरे पाठ्यबिन्दवः भवन्ति किल, अत्र स्फोरकपत्रं पाठ्यबिन्दवः इत्यादि सर्वं सः स्थापितवान् सम्यक्। 67 गृहेषु, इत्युक्ते 600 गृहेषु
सः सम्पर्कं कृतवान् आसीत् 600 पत्रकाणि 15 दिनात् पूर्वमेव वितरणं कृतवान् आसीत् इत्यस्मात् दिनात् तस्मिन् दिनात् संस्कृतभाषणशिबिरमस्ति भवन्तः आगच्छन्तु तस्य चिन्तनमासीत् 30-40 जनाः आगमिष्यन्ति कति गृहेषु सम्पर्कं कृतवान् 600 गृहेषु सम्पर्कं कृतवान् अत्र आगमिष्यन्ति जनाः सम्यक् 3 शिबिरम् आसीत् समयः आसीत् सः 3 अभवत् बहु उत्साहः आसीत् तस्य हृदये यथा भवतां सम्मुखे अस्ति उत्साहेन सः बहु तथा 3 अभवत् अस्तु आगमिष्यन्ति जनाः सपा 3 अभवत् अस्तु जनाः आगमिष्यन्ति 3:30 भविष्यति अस्तु जनाः आगमिष्यन्ति एवं कृत्वा 4 अभवत् 5 अभवत् 6 अभवत् इत्युक्ते कति घण्टा गतं घण्टात्रयं गतम् एकः अपि तत्र न आगतः एकः अपि तत्र न आगतः किमर्थं न जानामि अहमपि न जानामि सः बहु हतोत्साहितः अभवत् अनन्तरं यदा सः सर्वं कुर्वन् आसीत् कि सर्वं स्थापयामि अहं स्वस्य स्थाने किमपि तत्र कोऽपि आगतवान् न तदा 6:30 एकः आगतवान् कः आगतवान् एकः व्यक्ति सः अपि 80-60 उपरि एव आसीत् सः तस्य आयुः यदा आसीत् तस्य 60 मध्ये एव आसीत् तस्य एकः आगतवान् किञ्चित् समयानन्तरं एकः इतोपि आगतवान् तस्य समानेव वयः आसीत् सः तस्य हासः अपि आगतम् अनन्तरं तस्य हतोत्साही अभवत् 600 गृहेषु सः सम्पर्कं कृतवान् समयः आसीत् 3 3:30 एकः आगच्छति तस्य आयुः कः 60तः उपरि अस्ति एकः इतोपि 15 निमेषानन्तरम् आगत्य सः प्रकोष्ठात् बहिः गत्वा स्वस्य अधिकारी महोदयस्य कृते दूरवाणीं कृतवान् महोदय अहम् एवं कृतवान् गत 5-10 दिनेषु अहं यावत् परिश्रमं कुर्वन् अस्मि किन्तु तस्य प्रभावः इदानीम् अहं 3 अहं शिबिरम् आसीत् कोऽपि न जनत्रयम् इदानीं सन्ति ततः प्रति उत्तरं किम् आगतं वाह 3 उत्तमं भवान् चालयतु ततः उत्तरं किम् आगतं वाह 3 भवान् चालयतु शिबिरम् सः अपि तस्य मनसि आगतं किं वदति अहं 600 गृहेषु सम्पर्कं कृतवान् जनत्रयं घण्टात्रय विलम्बेन आगतवन्तः एषः वदति चालय अस्तु सः शिबिरं चालितवान् तस्मिन् दिने शिबिरं चालितवान् 6:30 शिबिरं तस्य आसीत् सः 7:30 पर्यन्तं शिबिरं चालितवान् समयः कः आसीत् 3 कदा आरम्भं कृतवान् 6:30 आरम्भं सः 1 घण्टा पर्यन्तं सम्पूर्ण एफर्ट यद् भवति न सम्पूर्ण एकमपि एफर्ट तस्य एवं न आसीत् कि अहं जनद्वयम् अस्ति या एकः जनः अस्ति तर्हि अहं तथैव पाठयामि सः सम्पूर्ण यावत् सज्जता सः कृतवान् आसीत् सः सम्पूर्ण सम्यक्तया सः शिबिरं चालितवान् 1 घण्टा अनन्तरं यथा शिबिरं भवति तथैव सः शिबिरं चालितवान् अनन्तरम् अन्ते यदा ऐक्यमन्त्रम् अभवत् सूचनाः अभवन् तदा सः जनत्रयमपि ते ये आगतवन्तः तत्र तैः सह गोष्ठीं कृतवान् अनन्तरं गोष्ठीं कृत्वा एवमेवम् आसीत् भवान् बहु सम्यक् पाठयति वयं किं कर्तुं शक्नुमः अत्रत्य वार्ता नास्ति एतत् दक्षिणक्षेत्रस्य वार्ता अस्ति तत्र संस्कृतं नास्ति एव आसीत् पूर्वम् इदानीं तु बहु अधिकम् अस्ति तो सः समापने यदा समापनं कृतवान् तदा कति जनाः आसन् भवन्तः वक्तुं शक्नुवन्ति 35 जनाः तस्य आशयः किम् आसीत् कि 30-20 जनाः आगमिष्यन्ति किन्तु यदा एतत् प्रत्यक्ष घटना अस्ति अहमेकाम् इतोपि घटना श्रावयानन्तरम् अहं वदिष्यामि कि वयं किं कुर्मः इतः गत्वा अस्माकं कार्यं किं कथं योजना कथं कीदृशी वयम् इतः गत्वा स्वस्य आत्मविश्वासं वर्धयामः कथम् अहं संस्कृतस्य सम्यक् कार्यं कर्तुं शक्नुमः इति मनसि एव यदा आगच्छति तदा समापने तत्र 35 जनाः आगतवन्तः तस्य संघटनमन्त्री अपि सम्यक्तया आगतवान् उद्बोधनम् अभवत् तत्र
इदानीं तस्मिन् क्षेत्रे मुत्तूर् इति ग्रामः निर्मितः अस्ति तत्र भवन्तः यत् पठन्ति अहं वदामि केवलं तत्र मुत्तूर् इति ग्रामः निर्मितः दक्षिणक्षेत्रे तस्य प्रभावः एतादृशी भवति मनसि यत् किमपि अस्ति कदापि अस्माकं मनसि इत्युक्ते आत्मविश्वासः न्यूनः न भवेत् न अत्यधिक आत्मविश्वासः भवेत् ओवर् कान्फिडेन्स् इति वक्तुं शक्यते कि अत्यधिक आत्मविश्वासः न आवश्यकः न अत्यधिक हतोत्साहितः सामान्य या गतिः अस्ति तस्मिन् गतिमध्ये वयं चलामः चेत् जीवनं निश्चयेन सफलं भविष्यति अस्माकं संस्कृतमपि सम्यक् भविष्यति इत्युक्ते वयं सम्यक् कार्यं कर्तुं शक्नुमः एकमितोपि अहं किमर्थम् एतादृशी कथां भवतां कृते श्रावयन्नस्मि किमस्ति यदा पर्यन्तम् अहं प्रथमे उक्तवान् किमपि कार्यस्य लक्ष्यं भवति लक्ष्यं विना यदि अहं कार्यं करोमि चेत् मम कार्यस्य सफलता न भविष्यति इत्युक्ते अहं तस्मिन् मार्गेपि गच्छामि चेत् अस्माकं मार्गः एव निश्चितः नास्ति न अहं कस्मिन् मार्गे गच्छन् अस्मि तर्हि यस्य कस्यापि अत्र आगतवन्तः सप्तदिने अहम् अत्र पठितवान् तर्हि तस्य उपयोगः कः तस्य लक्ष्यं किम् इतः गत्वा अहं किं करिष्यामि एकम् इतोपि घटनां श्रावयामि अनन्तरम् अहं वदामि 2011तमे वर्षे अस्माकं विश्वपुस्तकमेला आसीत् संस्कृतभारत्याः वर्ल्ड बुक फेयर इति नाम्ना आसीत् बेंगलोर मध्ये आसीत् 11तमे वर्षे 2011 11 वर्ष पूर्वमेव तत्र वयं गतवन्तः सर्वेपि गतवन्तः तत्र एका घटना अभवत् तत्रैव वयं यदा गच्छन्तः स्मः तो भवन्तः सर्वे पश्यन्ति एव रेल स्थानके केनापि केऽपि उन्मत्तः इत्युक्ते लघु बुद्धिः किञ्चित् एवमेवं किमपि उत्थापनं कृत्वा खादन्ति एव खादन्ति न कि किमपि पागल जिसको हम बोल सकते हैं कि पागल जनाः सन्ति सः किमपि तथा स्वीकृत्य एवं करोति तस्य हस्ते किमपि तत्रैव यत् बडा यत् किमपि भवति तदेव आसीत् सः एवं करोति एवं खादति एवं करोति एवं खादति एकः पृष्टवान् तत्र भवान् किं करोति एतत् सः उक्तवान् कि अहं चिन्तयामि मम हस्ते नमक अस्ति अहं नमकेन सह किं कुर्वन् अस्मि लवणेन सह खादन् अस्मि ओ बहु उत्तमं तथा आगतवान् उक्तवान् चिन्तयन्तु सः उन्मत्तः न्यूनबुद्धिः तस्य चिन्तनं किं दृशं सः किं चिन्तयति ओहो अहं लवणेन सह खादन् अस्मि तस्य बुद्धि अस्माकं बुद्धि इत्युक्ते निम्न उच्च बुद्धि मध्ये भेदः कः यदि चिन्तनमेव करणीयं चेत् उत्तमं चिन्तनं रसगोलकेन सह अहं खादन् अस्मि नास्ति किमपि हस्ते मम किन्तु अहं रसगोलकेन सह खादन् अस्मि अस्माकं चिन्तनम् उत्तमं भवेत् अस्माकं चिन्तने दरिद्रता न भवेत् अस्माकं चिन्तनं यदा उत्तमं भवति तदा अहं कार्यं सम्यक् कर्तुं शक्नोमि अस्माकं चिन्तने एव बोलते हैं ना हमारे संस्कृत भारती में पत्थर से पानी निकालने का दम रखते हमारे जो बैठे हुए हैं पत्थर से पानी निकाल लेंगे चीटी दिखते में छोटी होती है लघु भवति पिपीलिका किंतु यदि गजस्य कर्णयोः गत्वा कर्तनं करोति चेत् गजः एव समाप्तं भवितुं शक्नोति तर्हि वयं संस्कृत शिक्षकाः संस्कृत छात्राः संस्कृत भारत्याः कार्यकर्तारः सामान्याः न सामान्य जनाः न एव स्मः वयं कि वयं किमपि कार्यं न कर्तुं शक्नुमः या किमपि सम्यक्तया न कर्तुं शक्नोमि एतादृशः नास्ति अहं यदि मन में हो विश्वास पूरा हो विश्वास यदि मनसि सम्यक् धारणा आगच्छति न चेत् अहं किमपि कार्यं कर्तुं शक्नोमि तो मम प्रथमः प्रश्नः आसीत् कि वयम् इतः गत्वा किं करिष्यामः तस्य किमपि वयं चिन्तनं कृतवन्तः वा कि अत्र 7 दिनानि पर्यन्तं विनय जी चन्दर जी शिवम जी सर्वे चीटिकावादनं कुर्वन्ति समयेन सत्रं गच्छन्तु समयेन पठन्तु कृष्णजी महोदय सर्वेपि वर्गाधिकारी महोदयस्यापि दृष्टिः भवति कि सर्वे किं कुर्वन्तः सन्ति ते तः गत्वा किं करिष्यामः वयम् इति मम प्रश्नः महोदय उक्तवान् सम्भाषण शिबिरं संस्कृतं पाठयामि कथं पाठयामः तस्य किमपि कापि रूपरेखा अस्ति वा कि भवन्तः कथं पाठयति अत्र किञ्चित् समस्या आसीत् नो चेत् अहं भवन्तं सर्वेषां कृते दर्शनमपि अकार्यं भवतु न तर्हि वयं किं करिष्यामः इतः वदन्तु भवन्तः अहं तु केवलं मम अभवत् कथा इदानीम् अहं भवद्भिः सह चर्चामेव करिष्यामि किं किं कर्तुं शक्नुमः इतः गत्वा एकम् उक्तवान् संस्कृतं पाठयामि इतोपि
किं करिष्यन्ति? न अहमपि उपविशामि, अहमपि न उपदिश्यामि यदि भवन्तः न वदन्ति चेत्। पठन् पाठनम् उत्तमम्। इतोपि अस्माकम् इतः गत्वा सर्वप्रथमम् उक्तवान् संस्कृतं पाठयामि। तो संस्कृतं कथं पाठयिष्यन्ति? प्रसारं उत्तमं सम्यक्। तर्हि इतः गत्वा संस्कृतं भवान् पाठयिष्यति, तर्हि तस्य किमपि लक्ष्यं भविष्यति वा? सम्यक्, विद्यालये महाविद्यालये भवान् संस्कृतं पाठयति। इतोपि लघु लघु बालकान् स्वीकृत्य उत्तमं, समीचीनं। लघु लघु स्वीकृत्य बालकान् संस्कृतं पाठयामि। उत्तमं। तर्हि अहं संस्कृतं पाठयामि, संस्कृतस्य प्रचार प्रसारं करोमि, बालकान् पाठयामि। तर्हि यः प्रतिदिनं न आगच्छति सः वदति महोदय अहं तु केवलं घण्टा 1 घण्टा पर्यन्तम् अहमेव आगन्तुं शक्नोमि, तर्हि तस्य कृते किं करिष्यन्ति भवन्तः? सप्ताहे एक बार। सप्ताहे एकवारं, सम्यक्। सप्ताहे एकवारम् अहं संस्कृतं पाठयामि। महोदय समयः न भवति सप्ताहे या इत्युक्ते प्रतिदिनं, तर्हि किं करिष्यन्ति भवन्तः? समयः एव नास्ति महोदय, बहु कष्टकरमस्ति प्रतिदिनम् आगमनम्, अहं किं कर्तुं शक्नोमि? यावत् समयः अस्ति तावत् अहं यावत् समयः अस्ति तावत् अहं पाठयामि। तर्हि सर्वप्रथमम् अस्ति कि भवन्तः इतः गत्वा यदि सम्भाषणशिबिरं चालयन्ति तर्हि किमपि सम्भाषणं पाठयन्ति, प्रतिदिनं यदि पाठयन्ति चेत् किं तस्य प्रयोगः कः? कथं करिष्यन्ति? कापि कल्पना अस्ति वा? कथं करिष्यन्ति? सम्भाषणं मया चालनीयम् इतः गत्वा, तर्हि तत् पूर्वं किं करिष्यन्ति भवन्तः? पूर्वम् अहम् अभ्यासं करोमि। अभ्यास कृत्वा अहम् अन्यजनाः शिक्षणं करिष्यामि। सम्यक् उक्तवती। सर्वप्रथमं मया यदि स्वकीयस्थाने सम्यक् तस्य अभ्यासः करणीयः, तस्मात् पूर्वं मया सम्पर्कः करणीयः। वै कुत्रापि अहं विद्यालये महाविद्यालये यदि शिबिरम् अहं चालयामि, तस्य शिबिरस्य गणना अस्माकं क्षेत्रे न भवति, इत्युक्ते अस्माकं संस्कृतभारत्यां न भवति। अस्माकं शिबिरस्य गणना कदा भवति? यदा अहं समाजे चालयामि, इत्युक्ते साक्षात् बस्ती मोहल्लायां यदि गच्छामः चेत् तत्र अहं साक्षात् गत्वा सम्पर्कं कुर्मः। एकस्मिन् स्थानं, यथा अत्र शिबिरमासीत्, अत्र स्थानं चर्चां कृतवन्तः कि महोदय अत्र शिबिरमस्ति, भवन्तः समयं यच्छन्तु, या स्थानं यच्छन्तु। तो सः स्थानं यच्छति, भवन्तः लिखन्ति चेत् उत्तमं भवति अस्माकं कृते। किमस्ति इतः गत्वा अहं श्रवणं कृत्वा विस्मरणं भविष्यति। किं किं करणीयम् अस्माकम् इतः गत्वा? किं किं कर्तुं शक्नुमः? सर्वप्रथमं मया किं करणीयं? सम्पर्कः करणीयः। सम्पर्कः इति महान् कार्यक्रमः, महान् कार्यम्। इत्युक्ते सम्पर्ककार्यमिति महान् कार्यमस्ति। सम्पर्केण विना किमपि न भविष्यति। यदा पर्यन्तम् अस्माकं सम्पर्कः नास्ति, असम्पर्के सङ्कोचः अपि न करणीयः। सम्पर्के सङ्कोचः अपि न करणीयः कि तस्य गृहे न गच्छामि, तस्य गृहे न गच्छामि। सर्वेषां गृहे गन्तव्यं, यत्र अस्माकं शिबिरमस्ति। तर्हि तत्र अहं गच्छामि, सम्पर्कं करिष्यामि। किं करिष्यामि? सम्पर्कं करिष्यामि। सम्पर्कं कृत्वा या तो किमपि सूचनापत्रकं भवति, सूचनापत्रक संस्कृत सम्भाषण शिबिरमस्ति, तस्य तत् पत्रमस्ति, वयं पत्रं निर्माणं कुर्मः। किं कुर्मः? सम्पर्कार्थं तु वयं गच्छामः एव, किन्तु अहं किं करोमि तत्र गत्वा? सम्भाषण भैया महोदय स्वारभ्य सम्भाषण संस्कृत सम्भाषण शिबिरमस्ति, भवन्तः आगच्छन्तु। तन्निमित्तं मया किं करणीयं? तन्निमित्तम् एकं पत्रं निर्माणं करणीयं, लघु सरल हिंदी भाषा। ये संस्कृत सीखने के फायदे, संस्कृत सीखने से क्या क्या चीजें होती? सामान्य किमस्ति हम प्रथम बारं गच्छन्ति न, साक्षात् यदि हम संस्कृतम् एव यच्छामि पत्रकं, ते न पठिष्यन्ति एतत् किमस्ति कथमस्ति। तर्हि अहं किं करोमि? लघु सरल भाषया, इत्युक्ते हिंदी भाषया अहं या स्थानीय भाषा यथा अत्र तो सामान्य हिंदी एव अस्ति अस्माकं क्षेत्रे, तो हिंदी भाषया वयं पत्रं निर्माणं करिष्यामः। तस्य पत्रस्य वितरणं करिष्यामः। तत्र सम्यक् लेखनं भवेत्, अधः संस्कृतभारती या किमपि यत्किमपि सम्पर्कः इति सम्यक्तया पत्रं भवेत्। अनन्तरं वयं गणरचनां यदि कुर्मः, यदि गण नास्ति अत्र, द्वित्रिजनाः एकस्मिन् स्थानात् आगतवन्तः, तर्हि गणसह यदि गच्छामः चेत् तदपि वरं, नास्ति चेत् अहम् उदाहरणं भवतां कृते कथां श्रावितवान् अस्मि प्रथमः एव।
वयम् एकाकी एव गत्वा 5-6 जनैः सह मेलनं व्यक्तिगत मेलनं कृत्वा महोदय यत्र एवमस्ति तत्र एकम् इतोपि यत्र वयं शिबिरं कुर्मः तत्रत्य संयोजकः अपि निर्मातव्यः कोऽपि प्रतिष्ठित व्यक्ति तो भवति एव अत्र एकम् उदाहरणमेव अस्ति अत्र एवं चलन् अस्ति अत्र एकम् उदाहरणम् अस्ति भवतां कृते यदि भवन्तः पठन्ति चेत् स्वयमेव अवगमनं भवति तत्रत्य संयोजक निर्माणं कुर्मः कि महोदय एतत् सम्भाषण शिबिरमस्ति एतत् दिनाङ्कारभ्य एतत् दिनाङ्कपर्यन्तं सम्भाषण शिबिरं भविष्यति भवन्तः अत्र आगच्छन्तु इति भवतां केवलं भवतां नाम आवश्यकमस्ति भवान् अनुमति ददाति चेत् वयं नाम स्वीकुर्मः सः संयोजकः अपि कर्तुं शक्नुवन्ति तत्रत्य व्यवस्थापक एकः व्यवस्थापकः इत्युक्ते गणत्रयम् अभवत् गणे कति जनाः अभवन् त्रयः भवान् एकः चतुर्थः इत्युक्ते 4 जनाः अभवन् भवतां गणे निर्मितः यत्र नास्ति गणः तस्य गणस्य निर्माण प्रक्रिया अपि अस्माकं सम्मुखे अस्ति वयं गणस्य रचना अपि अभवत् गणरचना अभवत् एकः संयोजकः एकः सह संयोजकः एकः व्यवस्थापकः सम्भाषण शिबिरस्य वयं सम्पर्कं कृतवन्तः सामान्यम् उद्घाटन कार्यक्रमं कुर्मः बहु बृहत्तमः उद्घाटन कार्यक्रमस्य आवश्यकता न भवति कि बहु तथा किमपि समापनं सम्यक् कर्तुं शक्नुमः किन्तु वयं सर्वप्रथमं किं कुर्मः सामान्य उद्घाटनं सामान्य सरस्वती मातुः पूजा अनन्तरम् अतिथि सामान्य यत् सः प्रतिष्ठित यत् कोऽपि अस्ति तम् आवाहनं कुर्मः तस्य आवाहनं कुर्मः अनन्तरं सामान्य उद्घाटनं कुर्मः सम्भाषणशिबिरस्य आयोजनं छात्राः कियदपि भवन्तु अहं प्रथमे एव उक्तवान् कियदपि भवेत् द्वे वा 4 वा 6 वा 7 वा अस्माकम् उत्साहे अस्माकं पाठने न्यूनता न भवेत् इति अस्माकं लक्ष्यं भवति इत्युक्ते लक्ष्यं विना किमपि न भवति यदा वयम् अस्माकं पाठनशैलीं दृष्ट्वा जनाः आकर्षिताः भवन्ति अस्माकं पाठनशैली या अस्ति अत्यन्तं वैज्ञानिकी अस्ति तस्य इदानीं पर्यन्तं के बहवः जनाः शोधकार्यमपि कृतवन्तः तर्हि शोधकार्यं यदा कुर्वन्ति तदा पक्षद्वयं भवति तस्य लाभः तस्य हानिः अद्य पर्यन्तं तस्य हानिः एकमपि बिन्दुः न आगतः सम्भाषणशिबिरस्य अद्य पर्यन्तम् इत्युक्ते 40 वर्षाणि व्यतीतानि सन्ति एकमपि लक्ष्यम् एकमपि जनः इत्युक्ते तस्य गुणम् एव स्वीकृत्य अद्य न जाने का योजना निर्मिता सम्भाषणशिबिरस्य इत्युक्ते 10 दिन पाठ्यबिन्दु आधारित एव अनेक योजनाः निर्मिताः तो तस्य पाठनं सम्यक् भवति अनन्तरम् उत्साहेन वयं 10 दिनापर्यन्तं सम्भाषणशिबिरं पाठयामः का उक्तवान् अहं विषयः का आसीत् लिखितवन्तः वा कोऽपि वक्तुं शक्नोति किं कुर्मः यदि प्रथमदिने द्वितीयदिने तृतीयदिने एतेषु कोऽपि वदन्ति वा चेत् उत्तमम् हाँ वदतु चिन्ता नास्ति सर्वप्रथमतः अहम् इतः गत्वा सम्पर्कं करिष्यामि उत्तमं सम्पर्कः करिष्यामि सम्पर्कं कृत्वा एकं पत्रं निर्माणं करिष्यामि सम्पर्कात् पूर्वमेव पत्रकं निर्माणं करणीयं सम्पर्कस्य योजना करणीया सम्पर्कनिमित्तं पत्रकं निर्माणं करणीयं पत्रकं भाषा लघु सरल स्थानीय भाषा आधारित पत्रं निर्माणं छापन कार्यं करिष्यामि तदनन्तरं गणनिर्माणं करिष्यामि सम्यक् गणः भवति सम्यक् सर्वं भवति अहमपि लिखामि अहमपि एवमेव न वदामि कि सर्वं लेखनस्य आवश्यकता भवति अस्माकं जीवने यदि लेखनस्य अभ्यासः नास्ति चेत् विस्मरणं भवति श्रुत्वा एव न स्थागनं भवति तर्हि यदि अहं लिखितवान् मम भाषणं कीदृशं यथा महोदया उक्तवती कि अहं सम्भाषणशिबिरं पाठनार्थं गतवान् अस्मि इत्युक्ते अहमत्र आगतवान् अस्मि तस्य सज्जता अस्ति कापि अहमत्र गत्वा किं करिष्यामि तर्हि तस्य सज्जता आवश्यकी तो घण्टाद्वयं शिबिरं यदि चालनीयं चेत् तस्मात् पूर्वं घण्टाद्वयं सम्भाषणशिबिरबिन्दवानाम् अभ्यासः करणीयः घण्टाद्वयं पूर्वम् अहम् इतः गत्वा सम्भाषणशिबिरं चालयामि किन्तु अहं साक्षात् गत्वा किं पाठयामि अस्माकं बुद्धौ न आगच्छति न वाक्यानि न निस्तरन्ति तर्हि तस्मात् पूर्वं वयं किं कुर्मः घण्टाद्वयं यदि घण्टाद्वयं 1 घण्टा शिबिरं क्षम्यताम् 1 घण्टा यदि शिबिरं चालनीयं चेत् घण्टाद्वयं यदि घण्टाद्वयं शिबिरं चालनीयमस्ति चेत् घण्टात्रयं न्यूनातिन्यूनं घण्टाद्वयं तु पठनीयमेव सम्पूर्णबिन्दवः इत्युक्ते मम नाम भवतः नाम सः एषः
तस्य उपस्थापनम् अभ्यासः प्रयोगः वाक्यम् अहं किं वदिष्यामि आदर्शः एकं भवेत् आदर्श भवेत् तादृशी सज्जता आवश्यकी अस्ति तर्हि घण्टाद्वयम् अध्ययनं करणीयं तदनन्तरं वयं सम्भाषणशिबिरं चालयामः सम्यक् इतोपि किं कर्तुं शक्नुमः पठितांशाः ये सन्ति यत् अहं पाठितवान् अस्मि यत् किमपि अहं पाठितवान् अस्मि तस्य सम्यक् दृढीकरणं कदा भविष्यति तस्य विश्वासः कथम् आगमिष्यति यदि अहम् आगतवान् मम महोदयः ज्येष्ठः महोदयः अस्ति रघुवंशी महोदयः मया सह संस्कृतेन सम्भाषणं कृतवान् अत्यन्तं प्रसन्नता तस्य दृढीकरणम् अस्ति इदानीं तस्य आत्मविश्वासः अस्ति भवन्तः द्रष्टुं शक्नुवन्ति भवतां सम्मुखे उदाहरणरूपेण सन्ति तस्य सह मया सह संस्कृतेन सम्भाषणं किमर्थम् अत्र यत् पाठितवन्तः तस्य पाठने दृढीकरणमस्ति इत्युक्ते यद् वयं पाठयामः तस्य दृढीकरणम् आवश्यकमस्ति इत्युक्ते परिपक्वता तत्र महती आवश्यकता अस्ति नो चेत् वयं पठामः गच्छामः पाठयामः ते गच्छन्ति तस्य कथं भवति अस्माकं यदस्ति तस्य उपस्थापने महती आवश्यकता उपस्थापनं याद बोलते हैं फर्स्ट इंप्रेशन इज द लास्ट इंप्रेशन आपका प्रेजेंटेशन और पहला प्रेजेंटेशन सएव सर्वप्रथम उत्तमं भवति शिक्षकः एकम् इतोपि महत्वपूर्ण बिन्दुः अस्ति कि सम्भाषणशिबिरम् अहं चालितुं गतवान् अस्मि आदर्श शिक्षकः भवेत् अस्माकं सम्पूर्णमपि अभिनयेन भवति इत्युक्ते या परिकल्पना बुद्धौ अस्ति समाजे कि संस्कृत शिक्षकः कीदृशः तस्य बुद्धौ अपि आगत्य अहं सामान्य वेशभूषा धृतवान् अस्मि एकः आदर्शः यदि अहं करांशुकं युतकं यत्किमपि अपि धरामि तत्र आदर्शत्वं भवेत् आदर्श शिक्षकः संस्कृत शिक्षकः इत्युक्ते आदर्श शिक्षकः तस्य वेशभूषां दृष्ट्वा एवं नास्ति कि अहं संस्कृत सम्भाषण शिबिरं पाठितुं गच्छन् अस्मि तर्हि अहं धौतवस्त्रं धारयामि करांशुकं धारयामि एतदेव धृत्वा एव पाठयामि तथा नास्ति एवमपि नास्ति कि यदहम् ऊरुकं धारणं कुर्वन् अस्मि तत्र किमपि फटा अस्ति एवं यत्किमपि अस्ति तदपि न भवेत् आदर्शः भवेत् सामान्यं भवेत् आदर्शः भवेत् तस्य केशः कीदृशः कथं तदपि इत्युक्ते लघु लघु अस्माकं यदा वयम् इतः गच्छामः न चेत् भवन्तः वक्तुं शक्नुवन्ति कि हा कोऽपि अस्ति आदर्शः इत्युक्ते रोल् मॉडल् अस्ति मम अस्माकं जीवने अपि रोल् मॉडल् भवन्ति शिक्षकाः छात्राणां कृते रोल् मॉडल् एव भवन्ति ते स्वकीय मातुः विषये अधिकं न शृण्वन्ति पिता यदि वदति चेत् अपि न शृण्वन्ति किन्तु शिक्षकः यदि वदति इस प्रश्न का उत्तर ये है तो सः मात्रा सह कलहमपि करोति न न मम मैडम या मम शिक्षकः एतस्य उत्तरम् एतावदेव लिखामितवान् सत्यमस्ति किल सत्यमस्ति न तो कदा आगच्छति यदा भवन्तः शिक्षकाणां छात्राणां मध्ये स्वस्य विश्वासं स्थापयन्ति सः विश्वासः कथम् आगच्छति लघु लघु चिन्तने लघु लघु दोषस्य दूरीकरणे एव सा स्थितिः आगच्छति तर्हि तस्य कृते वयं लघु लघु सामान्य अब कोऽपि संस्कृत शिक्षकः अस्ति तत् चिट्टि धृत्वा एवं किमपि धृत्वा सः गच्छति पाठयति चेत् तस्य आदर्शं नास्ति महान् तिलकम् एवं संश्लेषणं कृत्वा गच्छति तदपि किमपि नास्ति सामान्यं तिलकं भवति सामान्यमिति अस्ति वास्तविकस्वरूपेण तत्रैव गच्छामः तथा एव गच्छामः स अस्माकं मुख्यमस्ति उपस्थापनमस्ति उपस्थापने यदि अस्माकं सम्यक् अस्ति चेत् तस्य अभ्यासः सम्यक् भवति इत्युक्ते किं भवन्ति प्रेजेंटेशन एंड इत्युक्ते अभ्यासः वक्तुं शक्यते पी इति भवन्ति ट्रिपल पी वदन्ति अभ्यासः अनन्तरं तस्य प्रयोगः यहं पाठितवान् सम्यक्तया पाठितवान् मम नाम भवतः नाम किन्तु तेषां मुखात् निस्सारणं भवेत् मम नाम भवतः नाम ते परस्परं चर्चां कुर्युः सः बालकः कः बालकः हस्ते लेखनी अस्ति हस्तेन खादति हस्तेन ताडयति इति तस्य तेषां कृते बोधः भवेत् सः बोधः कदा भविष्यति यदा अस्माकं सम्यक् प्रयोगः भविष्यति इत्युक्ते
उपस्थापनम् अभ्यासः प्रयोगः। इत्युक्ते प्रयोगः कथा परस्पर यदा सम्भाषणं भवति तदा तस्य प्रयोगः यदि भवति चेत् अस्माकं सम्यक् भवति। अहं शिबिरं चालयन्नस्मि किन्तु अहं शिबिरं केवलं वदन्नस्मि मम नाम भवतः नाम भवत्याः नाम भवतः नाम भवतः नाम सः बालकः तस्य बालकः एवं न, तस्य कृते प्रत्यक्षम् उदाहरणं किमपि चषकः इत्युक्ते अहं यत् वदन्नस्मि तस्य प्रत्यक्षम् उदाहरणं भवेत्। भवन्तः स्वस्य गृहं पश्यन्तु, इतः उपविष्टे आप अपने घर को याद करिए, जहां पे जूते उतारते हैं जाकर के उस घर को याद करिए जहां पे रखते हैं, टेबल को याद करिए जहां पे टेबल रखी हुई है, सब चित्र आ गया होगा आपके मन में। कहां पे बैठ के आप न्यूज़पेपर पढ़ते हैं, कतः उपविश्य भवन्तः दूरदर्शनं पश्यन्ति, सर्वं स्मरणमस्ति। किमर्थमस्ति किमर्थमस्ति तस्य प्रात्यक्षिकमस्ति, प्रत्यक्ष है वो, सम्मुखे तस्य दर्शनं भवति। तदर्थं सः अद्यापि भवान् उपविष्टवान् अस्ति किन्तु गृहे अस्ति, दूरदर्शनं पश्यन् अस्ति। हम यहाँ बैठे लेकिन हम टीवी देख रहे हैं, कहाँ? घर में है कि नहीं? सर्वमस्ति, सम्यक् अस्ति। किमर्थं कि मम स्मरणे अस्ति, तस्य का किमपि विशेषः तु अस्ति। किमर्थं? प्रत्यक्ष। तर्हि मम पाठनं प्रत्यक्ष पाठनं भवति। प्रत्यक्ष विधिना एव वयं पाठयामः। आंग्ल विद्यालये या आंग्लीयाः जनाः ये लघु लघु शिशवः, अहं तु आंग्ल विद्यालये अस्मि, अहं तत्र सर्वं पश्यन् अस्मि। सामान्यतः सर्वेपि शिक्षकाः या पठन्तः पाठयन्तः सन्ति, तो सः आंग्लं न जानाति। या शिशु पैदा होकर के अंग्रेजी नहीं बोलता है, फॉर एप्पल एप्पल दे दो मॉम, न वदति सः, वदति वा? यदा सः प्री नर्सरी मध्ये गच्छति तस्य दर्शनं कारयन्ति शिक्षकाः। एप्पल, बनाना, इतोपि अन्य अहं तु अधिकम् आङ्ग्लं न जानामि, किन्तु अन्य उदाहरणं दृष्ट्वा तेषां सम्मुखे स्थापयन्ति। अनन्तरं व्हाट इज योर नेम व्हाट इज योर नेम, ते सम्भाषणं कुर्वन्ति परस्परं। मदर टीचर ये भवन्ति, ते सम्भाषणं कुर्वन्ति। व्हाट इज योर नेम, व्हाट इज योर फादर नेम, ते प्रत्यक्ष उदाहरणं प्रत्यक्षं दत्वा ते पाठयन्ति। तदा छात्राणां मनसि अन्तरङ्गे तेषां कण्ठस्थं भवति, ते सम्यक्तया सम्भाषणमपि कुर्वन्ति। तर्हि वयं यदि प्रत्यक्षविधिना पाठयामः चेत् अस्माकं सम्भाषणशिबिरं सफलमस्ति। तस्य कृते पाठ्योपकरणानि, तस्य कृते किं कुर्मः? पाठ्योपकरणानि अपि आवश्यकानि, आदर्श पाठ्योपकरणानि। कोरोना कालः आसीत्, मध्ये एक वर्षद्वयं तु एवमेव आसीत्। अनन्तरं मध्ये इदानीं सामान्य जायमाना आसीत्, तदा दूरवाणी आगता मम समीपे, हो पवनः भवतां गत्वा शिबिरं चालनीयमस्ति। अहं तु विषये चिन्तनं कृतवान्, वर्षद्वयात् किमपि पाठ्योपकरणानि एव न सन्ति, तस्य कृते किं करोमि? तदा अन्वेषणं कृतवान्, तस्ततः न प्राप्तम्। अनन्तरं प्राप्तं, किन्तु सम्पूर्णं वर्षद्वये स्यूतमध्ये आसीत्, सर्वं नष्टम् आसीत्। तर्हि सूचीनिर्माणं कृतवान्, आकारान् एवं अकारान् नपुंसकलिङ्गे सूचीनिर्माणं कृतवान्। का वस्तु अहं किं वस्तु अहम् आनेतुं शक्नोमि। वस्तु अपि तादृशी अस्माकं यत् बहु सूक्ष्म अस्ति। अहं शिबिरं चालयामि, किन्तु शिबिरं कथं चालयामि, शिबिरे का समस्या आगच्छन्ति, इतः गत्वा करिष्यन्ति न करिष्यन्ति वा? करिष्यन्ति न, शिबिरं चालयति समस्या आगच्छति। अहं वाक्यं वदामि, सः चषकः, अब आगे वाक्य न आगच्छति, वस्तु एव नास्ति। भवतां समीपे वस्तु एव नास्ति। किमर्थं नास्ति? भवन्तः सूचीनिर्माणं न कृतवन्तः। वयं सूचीनिर्माणं न कृतवन्तः सम्यक्तया, यदर्थं वाक्यमेव नागच्छति। अहं सम्यक्तया पुल्लिङ्ग, स्त्रीलिङ्ग, नपुंसकलिङ्ग सम्यक्तया स्थापयामः। अत्र आदर्शशिबिरं भवति वा? किं शिवन्ति विनयजी, आदर्शशिबिरं भवति वा? अस्तु, भवति। तर्हि आदर्शशिबिरे भवन्तः पश्यन्तु, महोदय यद् अत्र पाठयति यः महोदय, सः वस्तुं कथं स्थापयति, कथं स्थापितवान् अस्ति। स्फोरकपत्रमस्ति, स्फोरकपत्रमस्ति सम्पूर्णं, किन्तु स्फोरकपत्रं भवन्तः सम्यक्तया सम्पूर्णं स्थापितवन्तः। प्रथमदिने किं पाठनीयं तदपि स्थापितं। षष्ठी अस्ति चेत् षष्ठीविभक्तिपत्रकम् एव तत्र भवेत्। वस्तूनां का वस्तु, किं केषां वस्तूनाम् आवश्यकता अस्ति, तेषां वस्तूनामेव सङ्ग्रहणं भवेत्। अहं पश्यामि, अनन्तरं स्थापयामि, तत्रैव स्थापयामि। तादृशी सूचीनिर्माणं करणीयम्।
अहं पाठितुं गतवान् 10 दिनानां पाठ्यबिन्दुः अस्ति मोबाइल मध्ये अस्ति अस्तु अहं दृष्ट्वा पठामि मम नाम भवतः नाम अब अग्रे किं पाठनीयम् अस्ति अहं सर्वे जानन्ति तत्र सर्वे पश्यन्तः महोदय मोबाइल में देख के बोल रहे हैं जैसे अभी मैं देख के बोल रहा हूँ सर्वे पश्यन्ति हाँ जङ्गम इत्यस्य उपयोगं कुर्वन्ति किन्तु आदर्शशिबिरः कथं भवति अत्र प्रोजेक्टर् नास्ति यदर्थम् न दर्शयितुं शक्नुमः तस्य कृते क्षमां याचयामि नो चेत् अस्माकं यद् बिन्दुः अस्ति तत् स्केच् वर्णलेखनी भवति वर्णलेखन्या लिखित्वा गच्छामः बिन्दुः सर्वं प्रथम दिनस्य या ये बिन्दवः सन्ति तेषां बिन्दूनां लेखनं भवेत् स्केच पेन तस्य कार्यं किं स्केच पेन द्वारा है महोदय पेन से हम लिख सकते हैं ना भवान यदि तत्र गत्वा सः महोदयः किन्तु यदि वर्णलेखन्या भवान् लिखितवान् अस्ति तस्य दर्शनं भवान् ततः अपि कर्तुं शक्नोति किमस्ति तस्य अक्षराणि उन्नतानि सन्ति इत्युक्ते बृहत् अक्षराणि सन्ति किन्तु बिन्दु मध्ये किं भवति लघु लघु भवन्ति न किन्तु तस्य अक्षराणि बृहत् बृहत् सन्ति तर्हि भवन्तः यदि लिखित्वा गच्छन्ति चेत् तस्य दर्शनं दूरात् एव भवति विषयस्य अग्रे गच्छन्ति विषये अपि अग्रे गच्छन्ति अधिक अभिनयः अपि न अभिनयः अपि सामान्यः मम नाम मम हस्तः कुत्र एवमस्ति एवमपि भवितुं शक्यते मम नाम पवनः मम नाम पवनः मम नाम पवनः भवतः नाम किम् अब किं हाथ इधर उधर कुत्रापि न गतवान् इत्युक्ते अस्माकं पाठनमपि आदर्शः भवेत् अभिनयः अपि शिक्षकस्य आदर्शः भवेत् तदर्थं महान् अभ्यासः आवश्यकः वदन्ति न अभ्यासेनैव कौन्तेयः तस्य कृते अभ्यासः किमर्थं घण्टाद्वयं यदि अहं शिबिरात् पाठनात् पूर्वं यदहं पठन् अस्मि तन्निमित्तं तर्हि अभ्यासः अस्माकं कृते महान् आवश्यकम् अस्ति तर्हि अहं किम् उक्तवान् प्रत्याक्षिकम् एवं सरलता अनन्तरम् अभ्यासस्य आवश्यकता अभ्यास अपि महान् आवश्यकमस्ति अनन्तरम् अहम् उक्तवान् एव कि यदा एतावत् बिन्दूनाम् उपरि भवन्तः सम्यक् विषयं स्थापयन्ति अभ्यासं कुर्वन्ति वाक्यानां स्मरणं पूर्वमेव कुर्वन्ति तर्हि भवतां सम्भाषणशिबिरं सम्यक् गच्छति तर्हि किं किं स्मरणमस्ति भवन्तः कर्तुं शक्नुवन्ति सर्वेपि करिष्यन्ति एव अनन्तरम् उक्तवान् कि यस्य मम समीपे समयः नास्ति अहं सम्भाषणशिबिरे महोदयेन आगन्तुं शक्नोमि या सम्भाषणशिबिरे आगतवान् अस्ति उभय कृते अपि किमपि एकस्य कृते नास्ति कि अहं सम्भाषणशिबिरे न आगतवान् अथवा सम्भाषणशिबिरं चालितवान् अहं किं करिष्यामि अस्तु भवान् सप्ताहे एकवारम् आगच्छतु कदा आगच्छामि महोदय रविवासरे आगच्छतु सोमवासरे आगच्छतु यदा अवकाशः अस्ति तदा आगच्छतु तन्निमित्तं मया किं करणीयम् अहं किं करोमि महोदय तत्र आगत्य भवान् सप्ताहे एकवारम् आगच्छतु सम्भाषणशिबिरम् अभवत् तस्य समापनम् अभवत् सम्यक् भव्यता सम्यक् फ्लैक्स इत्यादिकं सर्वं निर्माणम् अभवत् भवान् सम्भाषण शिबिर समापन अब सम्भाषण शिबिर समाप्त हो गया अब मम कार्यं समाप्तं प्रबोधन वर्गः समाप्तः अहम् इतः आगत्य सम्भाषण शिबिरं चालितवान् मम कार्यम् अभवत् लक्ष्यपूर्तिः अभवत् वा न अभवत् इदानीं किं करणीयं मया ये सम्भाषण शिबिरे अस्माकम् आगतवन्तः सन्ति तेषां कृते सप्ताहे एकवारं मेलनं कुर्मः औपचारिक मेलनं केवलं मेलनं कुर्मः किन्तु मेलनं कुर्मः तत्र मेलने आगच्छन्ति जनाः किं मेलने गप्पाष्टकं कुर्मः आं गप्पाष्टकं कुर्मः किन्तु अस्माकं गप्पाष्टकमपि औपचारिकं भविष्यति इत्युक्ते तत्रापि वयं यदि आगच्छामः यत् सम्भाषणशिबिरे पठितवान् अस्मि ध्येयमन्त्रं पठितवान् सुभाषितं पठितवान् इतोपि यत् किमपि व्याकरणदृष्ट्या विभक्ति इत्यादिकं पठितवान् तर्हि वयं निर्धारणं कुर्मः कि अहं सप्ताहे एते बिन्दवः सन्ति अहम् एतेषां बिन्दूनाम् अभ्यासं सप्ताहे एकवारं कुर्मः चेत् अस्माकम् अभ्यासेन सम्यक् अस्माकं सम्भाषणे दक्षता आगच्छति प्रतिदिनं न चलति किन्तु सप्ताहे एकवारं तत्र केऽपि आगन्तुं शक्नुवन्ति आयुः इति निर्धारितं नास्ति या भवान् सम्भाषणशिबिरे न आगतवान् तो भवतः प्रवेशः नास्ति एवं नास्ति तत्र भवान् सर्वेषाम् आवाहनं कर्तुं शक्नुवन्ति तर्हि तदपि तस्यपि योजना अस्ति 1 घण्टा निमित्तम् आगतवन्तः भवन्तः 1 घण्टा वयं किं कुर्मः समययापनं तु न कर्तुं शक्नुमः तर्हि तस्य कृते वयं किं कर्तुं शक्नुमः तस्य 1 निमेषे स्वीकरोमि तस्य कृते अपि अस्माकं कृते एका योजना भवति
कि अहं घंटा 1 घंटा इत्यस्य उपयोगं कथं करिष्यामि। 1 घंटा यदि अहम् आगतवान् अस्मि तस्य उपयोगं कथं कर्तुं शक्नुमः। ध्येयमन्त्रं वयं पठितवन्तः, ध्येयमन्त्रस्य अभ्यासं कुर्मः। भवन्तः पठितवन्तः सर्वेषां वक्तुं शक्नुवन्ति, कोऽपि वदति वा अत्र ध्येयमन्त्रं कस्यापि कृते कण्ठस्थम् आं महोदय अहं वक्तुं शक्नोमि, कोऽपि अस्ति वा? भवान् तु वदति, जानाति, इतोपि अहं जानामि। वदतु। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। पर्याप्तं। भवतां सम्भाषण शिबिरे अनुजः अपि आगच्छति, अनुजा अपि आगच्छति, ज्येष्ठः अपि आगच्छति, मध्यमः अपि आगच्छति। तर्हि ये सम्भाषण शिबिरे पठितवन्तः तेषामेव आवाहनं कृत्वा तैः सह एव तेषां द्वारा एव सम्भाषण इत्युक्ते ध्येयमन्त्रस्य अभ्यासं कुर्मः। या कापि सा तस्य या कोऽपि दोषः करोति तस्य अनन्तरम् अन्तिमे यदा सा कारयति तदा कदापि मध्ये तस्य दोषः अस्ति एतत् मा वदन्तु इति मा कुर्वन्तु। निमेषद्वयं भवन्तः ध्येयमन्त्रं कारितवन्तः। गीतस्य अभ्यासं, गीतमपि अस्ति, कृत्वा नवदृढ संकल्पं। सम्भाषण शिबिरे भवन्तः पठेत् तस्यपि अभ्यासः। निमेषद्वयं, पञ्चनिमेष गीतम् अभ्यासं कृतवन्तः। मम नाम, भवतः नाम, विभक्ति इत्यादिकं यत्किमपि पठितवन्तः सन्ति, इदानीं तस्य अभ्यासः 20 निमेषः इत्युक्ते 2, 5, 7, 20 कति निमेषाः अभवत्? 27 निमेषाः गताः। इदानीं कति निमेषाः अवशिष्टाः? इतोपि 1 घण्टा इत्यस्य अस्ति न, तर्हि भवन्तः तत्र इतोपि भाषापाकः इति इत्युक्ते भाषायाम् इतोपि किम् इतोपि अहं कथं मम भाषा सुदृढा भवेत् तत्रापि चर्चां कर्तुं शक्नुवन्ति। सुभाषितानाम् अनन्तरं 5 निमेष सुभाषितानाम् अभ्यासः अपि कर्तुं शक्नुवन्ति। 5 निमेष सुभाषित इति अभ्यासं कुर्मः। ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्, एवमेव अहम् अग्रे न जानामि, किन्तु श्लोकानां कण्ठस्थीकरणं तस्यापि एकः अभ्यासः अस्ति। कथं कारयितुं शक्नोति, कोऽपि कथं कण्ठस्थं भवति, श्लोक कण्ठस्थी बहु सरलतया भवति, बहु सरल बहु सहजेन भवति। कोऽपि वक्तुं शक्नोति अहं कथं कारयामि? श्लोक कण्ठस्थीकरणं कथं करणीयं? वदतु एकः प्रत्यक्षं। महोदय, 5-6 जनाः अस्माकं पार्श्वे सन्ति। विद्या ददाति विनयम्। उत्तमं, सम्यक्। एकः एषः बहु सरलः उपायः। प्रथमः इत्युक्ते विद्या ददाति विनयं, विनयात् याति पात्रताम्। भवतः विद्या ददाति विनयं, विनयात् याति पात्रताम्। एकम् इतोपि अस्ति। यथा बहु न्यूनः जनाः सन्ति, अहं सुभाषितस्य अभ्यासः कारणीयः। विद्या ददाति विनयम् एकं वारम् उक्तवान्। भवान् एकं तु पदच्छेदं कारयन्तु। पूर्वं तु विद्या ददाति विनयम् इति पदच्छेदं कारितवन्तः। अनन्तरं विद्या ददाति विनयम् एकवारम्, अनन्तरं भवन्तः 2 वारं वदन्ति, 3 वारं वदन्ति, एवमेवं क्रमेण भवन्तः श्लोकस्यपि कार्यं कुर्वन्ति। एतादृशी सम्पूर्ण पाठ्यबिन्दवः सन्ति अस्माकं कृते, भवन्तः सम्पूर्ण समयस्य उपयोगं कर्तुं शक्नुवन्ति। इतोपि इदानीं मम साप्ताहिकमेलनम् अभवत्, किन्तु अहम् इदानीं प्रतिदिनं संस्कृतं पठितुम् इच्छामि। प्रतिदिनं मया संस्कृतं पठनीयं। तर्हि तस्य कृते किं कुर्मः? तस्य अपि नियमः सः एव। किं समयः निर्धारितः भवेत्, स्थानं निर्धारितं भवेत् कि अहम् एतस्मिन् समये एतस्मिन् स्थाने आगच्छामि। अहं तस्यपि अस्माकं पाठ्यक्रमः भाषाप्रवेशः, किमपि एकं विषयं स्वीकुर्मः। भाषाप्रवेशः अस्ति, तस्य एव अहं प्रथमभागस्य, द्वितीयभागस्य, तृतीयभागस्य अभ्यासं क्रमेण कारयितुं शक्नुमः। इत्युक्ते अहं यदि दैनिकी मम कक्षा चलति, प्रतिदिनस्य कक्षा चलति, सम्भाषणशिबिरमेव प्रारम्भे स्वीकुर्मः। निरन्तर कक्षा चलिष्यति मम। सम्भाषणशिबिरं स्वीकृतवान्, साप्ताहिकमेलनं स्वीकृतवान्, सप्ताहे 1 वारं मिलितवान्, सप्ताहे 1 वारं कार्यम् अभवत्। अनन्तरं मम दैनिकी कक्षा इतः प्रारम्भः भविष्यति। तर्हि तस्य इतोपि भाषा दृढीकरणार्थम् अहं भाषाप्रवेशः अस्ति। प्रथमा द्वितीया दीक्षा अपि अस्ति, तस्य अहमपि प्रयोगं कर्तुं शक्नोमि। तत्र अधिकं इत्युक्ते वाक्यानि सन्ति, वाक्यनिर्माणप्रक्रिया अस्ति, तत्र अभ्यासं कर्तुं शक्नुमः। तत् कक्षात् भवन्तः चालयितुं शक्नुवन्ति।
बालकाः सन्ति इदानीम् अहं तत्र दैनिककक्षा मध्ये बालकाः न आगच्छन्ति इत्युक्ते तेषां कृते आनन्दः क्रीडा आवश्यकी तस्य कृते किं कर्तुं शक्नुमः बालकानां कृते पृथक् गणं कुर्मः तत्र किं गीताभ्यासः गीतगायनस्य अभ्यासः क्रीडा तु भवति संख्याक्रीडा कृतवन्तः संख्याक्रीडा नामस्मरणक्रीडा इत्युक्ते संस्कृते अपि क्रीडाः सन्ति भवन्तः क्रीडा अपि सम्यक्तया कारयितुं शक्नुवन्ति भवतां सम्मुखे प्रबुद्धजनाः सन्ति ते वदन्ति महोदय अहं तु सम्यक् पठितवान् अस्मि किन्तु मम कृते किमपि विशिष्टं सम्यक्तया भवन्तः गीताशिक्षणकेन्द्रमपि चालयितुं शक्नुवन्ति इत्युक्ते मया सम्भाषणशिबिरं चालनीयं साप्ताहिकमेलनं चालनीयं बालकेन्द्रं चालनीयं दैनिकी कक्षा चालनीयं गीताशिक्षणकेन्द्रं चालनीयं कथं चालनीयम् एतस्य इत्युक्ते शिक्षकः कीदृशः भवेत् तस्य योजना कीदृशी भवेत् कथं चालनीयम् इति अहं प्रथमे कथामेव स्थापितवान् समस्याः तु जीवने एव सन्ति जीवनस्य नामेव समस्या अस्ति यदि जीवने समस्याः न सन्ति चेत् जीवनं नास्ति जीवनं नास्ति किमपि आनन्दः नास्ति अद्यापि यथा अहं व्यक्तिगतं वदन् अस्मि द्वितीयकार्ये संलग्नः किमपि कार्यमेव कुर्वन् किन्तु आदेशः अभवत् इत्युक्ते आज्ञा अभवत् तर्हि मया गन्तव्यं किमपि कार्यं भवेत् न तत्र चिन्तनं न करणीयम् अहमेकां लघुकथां श्रावयित्वा अहं समापयामि इदानीम् अहं बहु चर्चां कृतवन्तः अनन्तरम् एकं लघुकथा भवतां कृते एव सम्भवतः श्रुतवन्तः न श्रुतवन्तः अहं न जानामि किन्तु एकः बालकः आसीत् सः प्रतिदिनं खादति सम्यक् भोजनं करोति उपविशति माताजी अस्ति पिताजी अस्ति सर्वे बहु कथा याद एषः तु प्रतिदिनं खादति किमपि न करोति खादित्वा उपविशति केवलं कार्यं करोति अस्तु अनुजः आसीत् लघु आसीत् बृहद् आसीत् तदा एवम् अभवत् अनन्तरं तेषां तस्य कृते सः गृहे आगत्य शयनं भोजनं शयनम् एकस्मिन् दिने पिता उक्तवान् भवान् इतः गच्छतु भैया भवतः कार्यम् अभवत् अहं भवतः कृते अहं भवतां पालनं भवान् अनुजः आसीत् लघु आसीत् तदा पर्यन्तं कृतवान् ज्येष्ठः अभवत् तदा कृतवान् अग्रे अहं न करिष्यामि भवान् गच्छतु इतः बहु तर्जनं कृत्वा तस्य इत्युक्ते अपमानं तु सह नहीं सकते अपमानं कृतवान् सः भवान् गच्छतु तथा पिताजी कदापि न चिन्तयति कि मम पुत्रः एवं करणीयं किन्तु किमपि निर्माणं करणीयमस्ति चेत् तस्य सः गच्छन् आसीत् मार्गे एकः आश्रमं चिन्तयतु तत्र आश्रमः आसीत् ओहो अत्र छात्राः सन्ति अत्र भोजनं लभ्यते अत्र गुरुजी अपि अस्ति पण्डितजी अस्ति सर्वं भोजनं लभ्यते अत्र व्यवस्था अभवत् स्वागतवान् गुरुजी महोदय मैं कुछ कर दूंगा मुझे आप भोजन दे देंगे किं करिष्यति भवान् वर्तनं करिष्यामि एवं करिष्यामि सर्वम् उक्तवान् सः अस्तु भवान् कर्तुं जानाति न महोदय अहं सर्वं जानामि करिष्यामि अस्तु सः तस्य कृते कार्यनिमित्तं मम भोजनव्यवस्था तु अभवत् इदानीं जाये किमपि भवेत् तस्य भोजनव्यवस्था निश्चिता तस्य कृते कार्यमासीत् मन्दिरस्य किमपि पात्राणि प्रसादं भवति तस्य प्रक्षालनं करणीयं स्थापनीयं तावत् कार्यं तस्य कृते भवति एकादशी आगतं मत्सु तस्मिन् दिने आश्रमे तु भोजनं निर्माणं न भवति ओ चिन्तितवान् किं करणीयम् भारद्वयं पाकशालायां गत्वा दृष्टवान् अत्र किमपि न भवति पाकशालायां बहु सः चिन्तनं कृतवान् किं करोमि सः गुरुजी समीपे गतवान् गुरुजी अद्य भोजनं न मिलिष्यति अरे भूत् एकादशी अस्ति अद्य आश्रमे भोजन निर्माणं न भवति ओहो गुरुजी मैं तो भोजन के बिना नहीं रह पाऊंगा अब मेरा कुछ विकल्प आवश्यकम् अस्ति भोजनेन विना तो मम जीवनं नास्ति अतः भवान् किं करोतु भण्डार गच्छतु तथा किञ्चित् पिष्टं स्वीकरोतु आलुकं स्वीकरोतु बहिः गत्वा नदी अस्ति यथा भवान् तत्रैव गत्वा पाचनं करोतु खादतु किन्तु शृणोतु भगवतः यदा भवान् पाकं करोति तदा प्रकृतेः इत्युक्ते किं वदति भोग इति भोग लगाना करोतु भवान् तत्र गत्वा अस्तु करोमि कथं करणीयं महोदय ये रामप्रसादी पाओ इति वक्तव्यं तर्हि भवता भोग सः गतवान् सम्यक् पाचनं कृतवान् सः तस्य अहं किमपि अन्तिमे वदिष्यामि सः सर्वं कृतवान् अनन्तरं यदा तस्य पाकः अभवत् सः उक्तवान् रामप्रसादी पावो आवश्यकं वास्तविक में भगवान् आगतवान्
सः आगतवान् एकाकी आगतवान् अरे यार हम तो सस्य एकस्य कृते भोजने दे सः आगतवान् अस्ति अहं किं करोमि सः तु अर्धमर्धं दत्त्वा खादति अग्रिम एकादशी यदा पुनः आगता सः पुनः गतवान् सः रामप्रसादी भावो ददाति राम सीताजी आगतवान् ओ एतत् राम जनद्वयस्य कृते आनीतवान् अहम् इतोपि अधिकं ददातु मम कृते द्वय अग्रिम पुनः तस्य आगतवान् रामप्रसादी भावो राम लक्ष्मण सीताजी आगतवान् त्रय चतुर्जनानां कृते अपि तस्य भोजनं कति जनानां कृते निर्माणं कृतवान् जनत्रय दो लोग आते हैं है ना जनद्वय आगच्छति जनत्रय आगच्छति तस्मिन् दिने चत्वारः आगताः ओहो अब किम अभवत् चत्वारः अग्रिमदिने सः गतवान् तदा गुरुजी समीपे सः यार प्रथमदिने गतवान् एतावत् स्वीकृतवान् द्वितीयदिने गतवान् तृतीयदिने विक्रयणं तु न करोति वा तस्य पृष्ठे पञ्चजनानां कृते ददातु महोदय बहु तथा भवति न्यूनं भवति गतवान् सः पञ्चजनानां कृते तथा भण्डारतः स्वीकृत्य गतवान् गुरुजी अपि तस्य पृष्ठे गतवान् किं पश्यामि एषः किं करोति सः सर्वं निर्माणं कृतवान् सर्वं पाठनम् अभवत् रामप्रसादी पावो पूरी सेना के साथ आ गए राम जी भगवान का अब बोले भगवान लो खाओ सर्वे भोजनं कुर्वन्ति सर्वे भोजनं कुर्वन्तः सन्ति अरे यार किसको भोजनं कारयन्तः अस्ति साहब तो अरे वो किं करोति भवान् एतत् किं कुर्वन् अस्ति अरे भवान् न पश्यति भो अत्र सर्वे सन्ति एते खादन्तः सन्ति कथं मूर्खः अस्ति वा उन्मत्तः अस्ति वा कोऽपि न सन्ति अत्र अरे दुविधामे आगतं महोदय किम् अहं किं करोमि भवन्तः एतां दर्शनं ददातु नो चेत् एतत् मम मरणं कारयिष्यति अग्रिमे अहं कुत्र गत्वा भोजनं करिष्यामि कुत्र गत्वा अहं कार्यं करिष्यामि उक्तवान् यार किं करोमि तो सः निवेदनं कृतवान् प्रार्थनां कृतवान् बालः कि महोदय भवान् मम गुरु कृते दर्शनं ददातु नो चेत् मम मृत्युः भविष्यति अग्रे मम आसनं मम भोजनं कुत्रापि न मिलिष्यति तस्य अनुमत्या इत्युक्ते सः निवेदनं कृतवान् कि अर्चनं ददातु तर्हि गुरुजी कृते सः भगवान् सम्पूर्ण सहित वानर सहितमपि तस्य कृते दर्शनं दत्तवान् तर्हि अहं किं वदन्नस्मि कि अस्माकं सरलता किमासीत् तस्य बालकस्य समीपे सरलता आसीत् सहजता आसीत् अस्माकं कार्यं किमपि आयोजनं नास्ति तस्य किमपि मम कृते तावत् तथा भविष्यति तावत् तथा भविष्यति किमपि नास्ति तस्य निस्वार्थम् अस्ति अस्माकं कृते यदि अहं निस्वार्थ भावेन अहं कार्यं करोमि संभाषणं चालयामि संस्कृतं पठामि चेत् परम वैभवं तो स्वयमेव गुरु अपि मैं तो पाऊंगा ही परम वैभव साथ में हम लोगों को भी परम वैभव दिलवा सकते हैं तो तस्य अहं संभाषणं शिबिरं चालित्वा साप्ताहिकं दैनिकी एतावत् महोदय आगतवान् एतावत् भाषणं दत्तवान् एतावत् बोधितवान् तस्य उपयोगः कः यदि अहं सरल भावेन सरल मनसा अस्माकं बुद्धौ यदि अहं कार्यं करोमि समय सर्वेषां समीपे 24 घण्टा एव अस्ति महोदय प्रातः कालात् इदानीं पर्यन्तं कार्ये एव अस्मि 24 से 25 घंटे नहीं होते वेल टाइम मैनेजमेंट यू किं वक्तुं शक्नोमि अग्रे अहं बहु समयः सञ्जातः निश्चयेन अद्य इतोपि वदिष्यामि इत्युक्ते समयः अस्माकं सर्वेषां समीपे सा एव अस्ति किन्तु वयं यदि टाइम एवं आत्मविश्वासः यदि अस्ति चेत् अहं सर्वमपि कार्यं कर्तुं शक्नोमि सरलता सहजता सरलता सहजता समस्या सर्वेषां सा एव अस्ति किन्तु समाधानं सा एव अस्ति इत्युक्ते यदि वयं परिश्रमं कुर्मः समस्याः आगच्छन्ति किन्तु समाधानमपि यदि एकस्मिन् हस्ते कोशे समस्या अस्ति तो द्वितीयकोशे समाधानमपि अस्ति वयम् अन्वेषणं कुर्मः स्वकीयजीवने सरलतां स्थापयामः निश्चलतां स्थापयामः चेत् निश्चयेन वयं संस्कृतकुटुम्बं संस्कृतमय सम्पूर्णं विश्वं करिष्यामः रचयेम संस्कृत भवनं धन्यवादः।